ॐ श्रीमहाशास्त्रे नमः ॐ विश्ववस्त्रे नमः ॐ लोकशास्त्रे नमः ॐ महाबलाय नमः ॐ धर्मशास्त्रे नमः ॐ वेदशास्त्रे नमः ॐ कालशास्त्रे नमः ॐ महाजसे नमः ॐ गच्छय नमः ॐ अङ्गपते नमः वास्तृत्पते नमः ॐ महाद्यूताय नमः ॐ गणादक्ष्याय नमः ॐ अग्रगण्याय नमः ॐ महागुणगणाय नमः ऋग्वेदरूपाय नमः ॐ नक्षत्राय नमः ॐ चन्द्ररूपाय नमः ॐ वलाहकाय नमः ॐ दुर्वाय नमः ॐ शय पृष्टये नमः ॐ अनामयाय नमः ॐ त्रिनेत्राय नमः दक्षमुषकाय नमः ॐ कल्वारकुसुमप्रियाय नमः ॐ मदनाय नमः ॐ माधवसुताय नमः ॐ मन्दारकुसुमप्रियाय नमः ॐ मादलासाय नमः ॐ वीरशास्त्रे नमः ॐ महासर्पविभूषताय नमः ॐ महासूराय नमः ॐ महाधीराय नमः ॐ महापापविनाशकाय नमः ॐ मासिहस्ताय नमः ॐ सरदराय नमः ॐ अलहलधरसुताय नमः ॐ अग्निनयनाय नमः ॐ अर्जुनपतये नमः ॐ अरङ्गामदनाथुराय नमः ॐ दुष्टगृहादीपाय नमः ॐ शास्त्रे नमः ॐ शरक्षणदीक्षिताय नमः ॐ राीच्छिताय नमः ॐ राजशेखराय नमः जोत्तमाय नमः ॐ मञ्जुलेशाय नमः ॐ वररुषय नमः ॐ वरदाय नमः ॐ वायुवाहनाय नमः ॐ वज्राङ्गाय नमः ॐ विष्णुपुत्राय नमः ॐ खप्राणय नमः ॐ बलोद्युताय नमः ॐ त्रिलोकज्ञानाय नमः ॐ बलाय नमः ॐ कस्तूरितिलकाञ्चिताय नमः ॐ पुष्कलाय नमः ॐ पूर्णधवळाय नमः ॐ पूर्णलेसाय नमः ॐ कृपलायाय नमः ॐ वनजनाधिपायाय नमः ॐ पशुहस्ताय नमः ॐ भयापहायाय नमः ॐ बखाररूपाय नमः ॐ पापज्ञाय नमः ॐ पाषण्डरुदिषाय नमः ॐ पञ्चपाण्डवसंरक्षकाय नमः ॐ परपापविनाशकाय नमः ॐ पञ्चव्रक्तकुमाराय नमः ॐ पञ्चाक्षकपारायणाय नमः ॐ पण्डिताय नमः ॐ श्रीधरसुताय नमः ॐ न्यायाय नमः ॐ कविचिने नमः ॐ रिणामधिपाय नमः ॐ कण्डयुजशे नमः ॐ तर्पणप्रियाय नमः ॐ सोमरूपाय नमः ॐ वन्यधन्याय नमः ॐ सर्पाण्डपापविनाशकाय नमः ॐ व्यग्रचर्मधराय नमः ॐ सूरिणे नमः ॐ कृपालयाय नमः ॐ वेणुवदनाय नमः ॐ कञ्चुकण्ठाय नमः ॐ कर्लवाय नमः ॐ किरीटदिविभूषिताय नमः ॐ दुर्जटिने नमः ॐ विरनिलयाय नमः ॐ वीराय नमः ॐ वीरेन्द्रवन्दिताय नमः ॐ विश्वरूपाय नमः ॐ विरपपतय नमः ॐ विविधार्धफलप्रदाय नमः ॐ महारूपाय नमः चतुर्वाहने नमः ॐ परपापविमोचकाय नमः ॐ नागकुण्डलाधराय नमः ॐ किरीटाय नमः ॐ जटाधराय नमः ॐ नागालाङ्कृतसंयुक्ताय नमः ॐ नात्नविभूषताय नमः इति श्री स्वामी सम्पूर्णम्